नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये क्षीरस्य एकाधिकारी मिल्मा क्षीरसङ्घः प्रति लीटर् क्षीरस्य 4 रूप्यकाणि वर्धापयितुं निश्चिताय। विधानसभा निर्वाचन पश्चात्तले एव मूल्यवर्धनप्रक्रिया स्थगितः आसीत्। मे मासस्य 9 दिनात् परम् अस्मिन् विषये निर्णयः सम्भवेत्। नूतनमूल्यक्रमः मे मासस्य 20 दिनात् प्राबल्ये भविष्यति। डिजिटल् गड्जेट्स् होम् किचन् अप्लयन्सस् मेखलासु विक्रये प्रथमश्रेण्याम् आनीय मैजी इण्डिया प्रैवेट् लिमिटेड् सङ्घः अतीतवित्तवर्षे 5,000 कोटि रूप्यकाणि लक्ष्यीकृत्य प्रारब्धाः प्रक्रमाः 6,000 कोटि रूप्यकाणाम् उपरि एव वर्तन्तः सन्ति। अतीतायां श्रावणदिनविपण्यां परस्यानां साहाय्येन 1,600 कोटि रूप्यकाणां विक्रयाः एव समभवन्। अस्मिन् वित्तवर्षे 500 कोटि रूप्यकाणां लक्ष्यं चलतीति सङ्घनेता श्री ए.के. शाजी महोदयः न्यवेदयत्। कर्मकराणां संख्या च 10,000 संख्यारूपेण वर्धापयति। अस्मिन् वित्तवर्षे 500 नूतनप्रदर्शनशालाः अपि आरभन्त। मञ्जु वार्यर्, टोविनो थोमस् प्रभृति ब्रांड अम्बासडर् संघः मैजी संघस्य मुख्य आकर्षकत्वं भवति। धन्यवादः।